श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 19तमः सर्गः। महोदरे तु निहते महापार्श्वो महाबलः सुग्रीवेण समीक्ष्याध क्रोधात् संरक्तलोचनः अंगदस्य च मूं भीमां क्षोभयामास सायकैः। स वानराणां मुख्यानाम् उत्तमाङ्गानि सर्वशः पातयामास कायेभ्यः फलं वृन्तादिवानिलः। केषाञ्चिदिषुभिर्बाहून् स्कन्धांश्चिच्छेदराक्षसः वानराणां सुसंक्रुद्धः पार्श्वं केषां व्यदारयत्। तेऽर्दिता बाणवर्षेण महापार्श्वेन वानराः विषादविमुखाः सर्वे बभूवुर्गतचेतसः। निरीक्ष्य बलमुद्विग्नम् अंगदो राक्षसार्दितं वेगं चक्रे महाबाहुः समुद्र इव पर्वणि। आयसं परिघं गृह्य सूर्यरश्मिसमप्रभं समरे वानरश्रेष्ठः महापार्श्वे न्यपातयत्। स तु तेन प्रहारेण महापार्श्वो विचेतनः ससूतः स्यन्दनात् तस्मात् विसंज्ञः प्राप तद्भुवि। सर्क्षराजस्तु तेजस्वी नीलाञ्जनचयोपमः निष्पत्यसु महावीर्यः स्वाद्व्यूहान्मेघसन्निभात्। प्रगृह्य गिरिशृङ्गाभां क्रुद्धः स विपुलां शिलाम् अश्वान् जघान तरसा स्यन्दनं च बभञ्जतम्। मुहूर्ताल्लब्धसंज्ञस्तु महापार्श्वो महाबलः अंगदं बहुभिर्बाणैः भूयस्तं प्रत्यविध्यत। जाम्बवन्तं त्रिभिर्बाणैः आजघानस्तनान्तरे रुक्षराजं गवाक्षं च जघान बहुभिः शरैः। जाम्बवन्तं गवाक्षं च स दृष्ट्वा शरपीडितौ जग्राह परिघं घोरम् अंगदः क्रोधमूर्च्छितः। तस्याङ्गदः प्रकुपितः राक्षसस्य तमायसं दूरस्थितस्य परिघं रविरश्मिसमप्रभम्। द्वाभ्यां भुजाभ्यां संगृह्य भ्रामयित्वा च वेगवान् महापार्श्वस्य चिक्षेप वधार्थं वालिनः सुतः। स तु क्षिप्तो बलवता परिघस्तस्य रक्षसः धनुश्च सशरं हस्तात् शिरस्त्रं चाप्यपातयत्। तं समासाद्य वेगेन वालिपुत्रः प्रतापवान् तलेनाभ्यहनत्क्रुद्धः
कर्णमूले सकुण्डले। स तु क्रुद्धो महावेगः महापार्श्वो महाद्युतिः करेणैकेन जग्राह सुमहान्तं परस्वधम्। तं तैलधौतं विमलं शैलसारमयं दृढं राक्षसः परमक्रुद्धः वालिपुत्रे न्यपातयत्। तेन वामांसफलके भृशं प्रत्यवपादितम् अंगदो मोक्षयामास सरोषः सपरस्वथम्। सवीरो वज्रसङ्काशम् अंगदो मुष्टिमात्मनः संवर्तयत् सुसंक्रुद्धः पितृतुल्यपराक्रमः। राक्षसस्य स्तनाभ्यासे मर्मग्नो हृदयं प्रति इन्द्राशनिसमस्पर्शं स मुष्टिं विन्यपातयत्। तेन तस्य निपातेन राक्षसस्य महामृधे पफालहृदयं चाशु स पपातहतो भुवि। तस्मिन्निपतिते भूमौ तत्सैन्यं सम्प्रचुक्षुभे अभवच्च महान् क्रोधः समरे रावणस्य तु। वानराणां च हृष्टानां सिंहनादश्च पुष्कलः स्फोटयन्निव शब्देन लङ्कां साट्टालगोपुराम्। महेन्द्रेणेव देवानां नादः समभवन्महान् मुहूर्तात् लब्धसंज्ञस्तु महापार्श्वो महाबलः अंगदं बहुभिर्बाणैः भूयस्तं प्रत्यविध्यत। अधेन्द्रशत्रुस्त्रिदिवालयानां वनौकसां चैव महाप्रणादं श्रुत्वा सरोषं युधि राक्षसेन्द्रः पुनश्च युद्धाभिमुखोऽवतस्थे। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 19तमः सर्गः।